महागणपतये नमः श्री संकष्टहरगणाधिपतये नमः प्रथम वर्ण पूजां समर्पयामि ओम वीरगणपतये नमः ओम शूरगणपतये नमः दूर्वायुं समर्पयामि हरसूनवे नमः दत्तूरवक्त्रं समर्पयामि लम्बोदराय नमः वदरीवक्त्रं समर्पयामि गजकर्णिकाय नमः तुलसीवक्त्रं समर्पयामि एकदन्ताय नमः चूतवक्त्रं समर्पयामि कपिलाय नमः एकदन्ताय नमः मल्लिकापुष्पं समर्पयामि विकटाय नमः नमः एकदन्ताय नमः चतुर्भावे नमः चतुराय नमः शक्तिसंविदाय नमः लम्बोदराय नमः शूर्पकर्णाय नमः हरिमाहिताय नमः आश्रितश्रीकराय नमः स्वयंकर्थाय नमः समर्पयामि गौरीपुत्राय नमः दूर्वायुं समर्पयामि एकदन्ताय नमः दूर्वायुं प्रत्यक्षदीपं समर्पयामि श्री संकष्टनेनु गणपति దేవుని కృప వలన ఎట్టి మనస్పర్ధలు లేక మంత్రి కుటుంబము సుఖశాంతులతో వర్ధిల్లును శ్రీ కృష్ణుడు ధర్మరాజుతో రాజా నీవును ఈ వ్రతమును దావించి కమలాసనస్థాన్ బాలాకహోళి ప్రతిభాంతనేత్రా Bye.